ॐ नमः कृष्णाय नीलाय शिकण्ठनिभाय च नमः निरूपाय कृतान्ताय च वै नमः नमो निर्मांसदेहाय दीर्घस्मसृजटाय च नमो विशालनेत्राय स्थूलरुम् च वै पुनः नमो दीर्घाय शुष्काय कालदंश्च नमोऽस्तु ते नमोऽस्तु कोटराक्षाय दुर्निरीक्षाय वै नमः नमो नीलमधुकाय नीलोत्पलनिभाय च नमो घोराय रौद्राय भीषणाय कराळिने नमस्ते सर्वभक्षाय बलिमुखनमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्कराभयदाय च अधो दृष्टे नमस्तेस्तु संवर्तक नमोऽस्तु ते नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते तपसादग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधाताय अतृप्ताय च वै नमः ज्ञानचक्षुर्नमस्तेस्तु कस्य पात्मजसूनवे तुष्टो तदासि वैराज्यं पृष्टो हरसि तत्क्षणा देवासुरमनुष्याश्च विद्याधरोरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः ॐ नमस्ते कोणसंस्थाय पिङ्गलाय नमोस्तुते ते नमस्ते बभ्रुरूपाय कृष्णाय च नमोस्तु ते नमस्ते रैद्रदेहाय नमस्ते चान्तकाय च नमस्ते यमसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दरूपाय शनैश्चर ते प्रसादं कुरु मे देव वरार्धोः मुपागतः प्रसादं कुरुदेवेश दीनस्य प्रणतस्य च ॐ नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः नमो निर्मांसदेहाय दीर्घश्मसृजटाय च नमो विशालनेत्राय स्थूलरोम्णे च वै पुनः नमो दीर्घाय शुष्काय कालदंश्च नमो नमोऽस्तु कोटराक्षाय दुर्निरीक्षाय वै नमः नमो नीलमधुकाय नीलोत्पलनिभाय च नमो घोराय रौद्राय भीषणाय कराळिने नमस्ते सर्वभक्षाय बलिमुखनमोऽस्तु ते सूर्यपुत्र भास्कराभयदाय च अधो दृष्टे नमस्तेस्तु संवर्तकनमोऽस्तु ते नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते तपसादग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधाताय अतृप्ताय च वै नमः ज्ञानचक्षुर्नमस्तेस्तु कस्य पात्मजसूनवे तुष्टो तदासि वैराज्यं। पृष्टो हरसि तत्क्षणा देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः ॐ नमस्ते कोणसंस्थाय पिङ्गलाय नमोस्तु ते नमस्ते बभ्रुरूपाय कृष्णाय च नमोस्तु ते नमस्ते रैद्रदेहाय नमस्ते चान्तकाय च नमस्ते यमसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दरूपाय शनैश्चर नमोऽस्तु ते प्रसादं कुरु मे देव वरार्धोः मुपागतः प्रसादं कुरुदेवेश दीनस्य प्रणतस्य च ॐ नमः कृष्णाय नीलाय क्षितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः नमो निरुमांसदेहाय दीर्घश्मसृजटाय च नमो विशालनेत्राय स्थूलरोम्णे च वै पुनः नमो दीर्घाय शुष्काय कालदंश्च नमोऽस्तुते नमोऽस्तु कोटराक्षाय दुर्निरीक्षाय वै नमः नमो नीलमधुकाय नीलोत्पलनिभाय च नमो घोराय रौद्राय भीषणाय कराळिने नमस्ते सर्वभक्षाय बलिमुखनमोऽस्तु ते नमस्तेस्तु भास्कराभयदाय च अधो दृष्टे नमस्तेस्तु संवर्तकनमोऽस्तु ते नमो मन्दगते तुभ्यम् निस्त्रिंशाय नमोऽस्तु ते तपसादग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधाताय अतृप्ताय च वै नमः ज्ञानचक्षुर्नमस्ते कस्य पात्मजसूनवे ष्टो ददासि वैराज्यम् पृष्टो हरसि तत्क्षणा देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः ॐ नमस्ते कोणसंस्थाय पिङ्गलाय नमोस्तु ते नमस्ते बभ्रुरूपाय कृष्णाय च नमोस्तु ते नमस्ते रैद्रदेहाय नमस्ते चान्तकाय च नमस्ते यमसंज्ञा नमस्ते सौरये विभो नमस्ते मन्दरूपाय शेनैश्चर नमोऽस्तु ते प्रसादं कुरु मे देव मुपागतः प्रसादं कुरु देवेश दीनस्य प्रणतस्य च